मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। गतपाठे विसर्गसन्धौ कानि सूत्राणि वर्तन्ते इति आपाततः उक्तम्। खरिपरे विसर्गस्य स्थाने कार्याणि विधीयन्ते। तत्रापि त्रिविधं कार्यम्। एकं तु सत्वं, द्वितीयं सकारः एव विकल्पेन भवति शरिपरे, पुनः कुप्पौ कप्पौ च इति सूत्रं वर्तते। तेन उपध्मानीयः जिह्वामूलीयः च विधीयते। ततः अन्यानि सर्वाणि सूत्राणि उपध्मानीय जिह्वामूलीययोः अपवादभूतानि। आरम्भे यानि सूत्राणि दृष्टानि तान्येव प्रधानानि सूत्राणि, सामान्यसूत्राणि। इतः परं यानि सूत्राणि वर्तन्ते अस्मिन् प्रकरणे सर्वाणि अपि पोः कप्पौ च इत्यस्य अपवादभूतानि सूत्राणि। तत्र एकं सूत्रं गतपाठे दृष्टं, सोपदादौ इति। विसर्गस्य सः भवति अपदाद्योः कुप्पोः परयोः इत्युक्तम्। तत्रापि सर्वेषु परेषु न, किन्तु चतुर्षु प्रत्ययेषु परेषु एव विसर्गस्य सकारः भवति इति अपि निरूपितं। पाश कल्प क काम्येषु एतेषु चतुर्षु एव विसर्गस्य स्थाने सकारः भवति इत्युक्तम्। तत्र कानिचन वार्तिकान्यपि आसन्। इदानीम् अग्रिमं सूत्रम् इणः शः। इणः शः इति अर्थः पूर्ववदेव। इणः परस्य विसर्गस्य षकारः स्यात् पूर्वविषये इति लिखितं। पूर्वविषये नाम पाशकल्पककाम्येषु एतेषु परेषु इणः परस्य विसर्गस्य षकारः। इन् भिन्नः, इन् अतिरिक्तः वर्णः चेत् तदा सकारः भवति। इणः अग्रे विसर्गः वर्तते चेत् षकारः, मूर्धन्यः षकारः भवति इति क्रमः। अतः एव पूर्वं यानि उदाहरणानि दत्तानि कुत्रापि इण् नास्ति। पयस् विसर्गात् पूर्वम् अकारः अस्ति। एवं यशस्, यशस्काम्यति, यशस्कं, सर्वत्रापि अकारस्य उदाहरणं दत्तम्। एवञ्च इणः अग्रे विसर्गः चेत् षकारः भवति। यदि अन्यः वर्णः चेत् तदा विसर्गस्य सकारः भवति इति क्रमः। तस्मात् अत्र इदानीम् इणः उदाहरणं प्रयच्छन्ति। सर्पिष्पाशं, सर्पिस् इति शब्दः। अत्र इन् सर्पि इकारः वर्तते। इणः अग्रे विसर्गः सर्पिः इति रूपं भवति। कुत्सितं सर्पिः, सर्पिः घृतं, कुत्सितं सर्पिः इत्यर्थे सर्पिष्पाशम्। अत्र विसर्गस्य स्थाने षकारः मूर्धन्यः भवति, सर्पिष्पाशम्। एवं सर्पिष्कल्पम्, ईषदसमाप्तौ कल्पप्रत्ययः, सम्पूर्णं घृतं न, घृतस्य निर्माणं क्रियमाणमस्ति, सम्पूर्णं घृतं न, तदा सर्पिष्कल्पम् इति प्रयोगः। अथवा घृतसदृशं किमपि अस्ति तदापि सर्पिष्कल्पम् इति वक्तुं शक्येत। एवं सर्पिष्कम् इत्यत्रापि षत्वं। सर्पिष्काम्यति, घृतम् इच्छति इत्यर्थे सर्पिष्काम्यति। अत्र इणः अग्रे विसर्गः वर्तते इत्यतः तस्य स्थाने षकारः मूर्धन्यः भवति। एवञ्च इणः अग्रे विसर्गः चेत् मूर्धन्यः षकारः, अन्यस्माद् वर्णाद् विसर्गः चेत् सकारः इति क्रमः। अस्तु, अग्रिमं सूत्रं नमस्पुरसोर्गत्योः। गतिसंज्ञयोः इत्यस्ति। गतिः इति व्याकरणशास्त्रे काचित् संज्ञा। गतिसंज्ञा विधायकानि बहूनि सूत्राणि वर्तन्ते। अष्टाध्याय्यां प्रथमे अध्याये प्रथमे पादे सन्ति। गतिश्च इति सूत्रमस्ति। ततः आरभ्य बहूनि सूत्राणि वर्तन्ते यत्र गतिसंज्ञा विधीयते। गतिः इति काचित् संज्ञा।
अत्र इदानीं किमुच्यते गतिसंज्ञयोः अनयोः नमस् पुनः पुरस् इति शब्दद्वयम् अव्ययमस्ति। अनयोः गतिसंज्ञा विधीयते। गतिसंज्ञायुक्तयोः अनयोः विसर्गस्य सकारः भवति कुप्पोः परयोः। एवञ्च कदा गतिसंज्ञा भवति इति प्रश्ने नमस् इति किञ्चित् अव्ययं। नमस् शब्दात् कृधातुः परे, कृधातुः नमः शब्दात् वर्तते चेत् तदा नमः शब्दस्य गति इति संज्ञा वर्तते। एवञ्च अतः उदाहरणमपि तादृशमेव देयं भवति। कृधातुः भवेत् तादृशमेव उदाहरणं देयं भवति। एवञ्च अत्र नमस् इति अव्ययं कृधातुः प्रयुक्तः नमस्करोति इति। कृधातोः प्रयोगे नमस् इत्यस्य गतिसंज्ञा वर्तते। गतिसंज्ञा अस्ति इति कारणात् अस्य विसर्गस्य स्थाने सकारः भवति। अतः नमः करोति इत्यासीत्, विसर्गस्य सकारे नमस्करोति इति रूपं। नमस्करोति, नमस्कर्ता, सर्वत्रापि विसर्गः भवति, विसर्गस्य स्थाने सकारः भवति। किन्तु इयं गतिसंज्ञा विकल्पेन कृधातोः प्रयोगे नमस् इत्यस्य गतिसंज्ञा विकल्पेन। अतः गतिसंज्ञा वर्तते चेत् सकारः, गतिसंज्ञायाः अभावे विसर्गः एव श्रूयते। तस्मात् नमः करोति इति प्रयोगः अपि समीचीनः। नमः करोति अथवा नमः करोति, कुप्पोः कः पौ च इत्यनेन जिह्वामूलीयः पक्षे विसर्गः। गतिसंज्ञा इति स्वीक्रियते चेत् तदा विसर्गस्य स्थाने सकारः। एवञ्च रूपत्रयमपि साधु। नमस्करोति, नमः करोति, नमः करोति। किमर्थम्? अस्य कृधातोः प्रयोगे विकल्पेन गतिसंज्ञा। तदेव उक्तं साक्षात् प्रभृतित्वात्। तत्र गतिसंज्ञा विधायके प्रकरणे साक्षात् प्रभृति निच इति किञ्चित् सूत्रमस्ति। एवञ्च तस्मिन् साक्षात् प्रभृति, साक्षात् इत्यादयः एवञ्च कश्चन गणः। साक्षात् प्रभृतिषु नमः शब्दः अपि पठितः। अतः साक्षात् प्रभृतित्वात्, साक्षात् प्रभृतीनि च इति सूत्रे अस्य पाठात्, तस्य नमः शब्दस्य पाठात् कृञः योगे, कृधातोः योगे विभाषा गतिसंज्ञा, विकल्पेन गतिसंज्ञा भवति। गतिसंज्ञायाः सत्वे नमस्करोति इति रूपं, गतिसंज्ञायाः अभावे नमः करोति अथवा नमः करोति इति रूपम्। एवं पुरस् इत्यस्य विषये पुरस् पुरोव्ययम् इत्यपि सूत्रमस्ति। इदमपि गतिसंज्ञाप्रकरणे विद्यमानं सूत्रम्। अव्ययस्य पुर् इत्यस्य गतिसंज्ञा भवति। अत्र तु नित्यं गतिसंज्ञा, विकल्पेन न। नमस् इत्यस्य विकल्पेन गतिसंज्ञा वर्तते कृञः योगे। पुर् इति अव्ययस्य नित्यमेव गतिसंज्ञा अस्ति। अतः पुर् इत्यव्ययस्य प्रयोगे सर्वदापि पुर् इति न पुरस्, पुरस् इति अव्ययस्य प्रयोगे सर्वदापि विसर्गस्य सकारः भवति। पुरस्करोति, पुरः करोति, विसर्गस्य सकारे पुरस्करोति। पुरस्कारः, पुरस्कर्ता, सर्वत्रापि विसर्गस्य स्थाने नित्यं सकारः। अत्र विकल्पः नास्ति। पुरः करोति इति प्रयोगः न सम्भवति। नमः करोति इति सम्भवति, विकल्पेन गतिसंज्ञा अस्ति इति कारणात्।
किन्तु पुरः करोति इति प्रयोगः न भवति। किमर्थं? नित्यं गतिसंज्ञा पुरस्थिति अव्ययस्य। अगतित्वान्नेह इति लिखितम्। अव्ययस्य पुरस्थित्यस्य एव गतिसंज्ञा। यदि अव्ययं न तर्हि गतिसंज्ञा नास्ति। तर्हि अव्ययभिन्न पुरःशब्दः अस्ति वा इति प्रश्ने अस्ति इति उदाहरणं दीयते अत्र। नगरी इत्यर्थे पुर् इति कश्चन शब्दः अस्ति। पूस्त्री पुरी नगर्यौ इति अमरकोशे। एवञ्च नगरी नगरम् इत्यर्थे पुर् इति किञ्चित् कश्चन शब्दः, रेफान्तः शब्दः। तस्य प्रथमाविभक्तौ एकवचने पूः इति भवति। पूः द्विवचनं पुरौ, बहुवचनं पुरः। अर्थात् अत्रापि पुरस् इति वर्तते। पुरस् इति बहुवचनं, सकारस्य स्थाने रेफः भवति, ततः विसर्गः, पुरः इति रूपम्। एवञ्च अत्रापि पुरःशब्दः अस्ति बहुवचने। पुर् इति रेफान्तः शब्दः, तस्य प्रथमाविभक्तौ बहुवचने पुरः इति रूपं भवति। अतः बहुवचने पुरःशब्दः अस्ति चेदपि तत् अव्ययं न इत्यतः तस्मात् पकारे परे प्रवेष्टव्याः, पकारे परे सकारः न भवति, विसर्गस्य सकारः न भवति। पुरः प्रवेष्टव्याः इत्येव, पुरस् प्रवेष्टव्याः इति सकारः नास्ति। अव्ययस्य पुरस्थित्यस्य एव गतिसंज्ञा। अत्र तु अव्ययं न। पुरः प्रवेष्टव्याः, नगराणि प्रवेष्टव्यानि इत्यर्थः पुरः प्रवेष्टव्याः इत्यस्य। अस्तु। एवञ्च नमस्पुरसोः गत्योः गतिसंज्ञकयोः अनयोः विसर्गस्य सकारः भवति कुप्पोः परयोः। कुप्पोः कवर्गे पवर्गे च कुप्पोः कप्पो च इत्यस्य अपवादः, अतः एव सर्वत्र कुप्पोः कुप्पोः इति अनुवर्तते। एवञ्च नमस्सित्यस्य विकल्पेन गतिसंज्ञा, पुरस्सित्यस्य नित्यं गतिसंज्ञा। पुरस्कृत्येव इत्येव रूपं किं? सत्यं, पुरस्कृत्य इत्येव रूपं। पुरः पुरस्कृत्य सत्यं। निष्कलङ्कः कथं भवति? निष्कलङ्कः इति अग्रिमेण सूत्रेण भवति। अग्रिमं सूत्रमस्ति इदुदुपथस्य चा प्रत्ययस्य इति। अनेनैव सूत्रेण निष्कलङ्कः इति रूपं सिद्ध्यति। कः अर्थः? इकार उकार उपथस्य, इकारोकारोपथस्य। सूत्रे इत उत उपथस्य इत्यस्ति। ह्रस्वः इकारः अथवा ह्रस्वः उकारः उपथायां भवेत्, तदा इकारोकारोपथस्य अप्रत्ययस्य विसर्गस्य। सः विसर्गः प्रत्ययस्य अवयवः न भवेत्। तादृशस्य विसर्गस्य षकारः भवति कुप्पोः परयोः। उदाहरणं पश्यामः, तदा स्पष्टं भवति। निस् इति कश्चन उपसर्गः, सकारः अस्ति निस् इति, तस्य विसर्गः भवति चेत् निः। निष् प्रत्यूहम् इति उदाहरणं दत्तं। प्रत्यूहः नाम विघ्नः, विघ्नस्य अभावः, निर्विघ्नम् इति पदं प्रयुज्यते। एवमेव समाने अर्थे निष्प्रत्यूहम् इति पदं, निर्विघ्नम् इति अर्थः। अत्र निः प्रत्यूहम् इति स्थिते इकारोकारोपधस्य अत्र निः इति अस्ति, इकारः उपधायां वर्तते। पुनः विसर्गः वर्तते। अयं विसर्गः प्रत्ययस्य विसर्गो न, निस् इति कश्चन उपसर्गः,
तस्य तत्र यः सकारः आसीत् तस्य स्थाने रेफः कृतः, तस्य रेफस्य स्थाने एव विसर्गः जातः। एवञ्च अयं प्रत्ययसम्बद्धः विसर्गः न, किन्तु उपसर्गसम्बद्धः विसर्गः। अतः एवञ्च अप्रत्ययस्य अयम् अप्रत्ययः विसर्गः, अप्रत्ययस्य विसर्गस्य इत्यस्ति। प्रत्ययस्य अवयवः अयं विसर्गः न भवेत् इति अर्थः। अत्र विद्यमानः निः प्रत्यूहम् इत्यत्र विद्यमानः विसर्गः प्रत्ययस्य अवयवः न, किन्तु उपसर्गस्य अवयवः। अतः अस्य विसर्गस्य षकारः भवति कुप्पोः परयोः। अत्र पकारः परे अस्ति, अतः विसर्गस्य षकारे कृते निष्प्रत्यूहम् इति रूपम्, निर्विघ्नम् इत्यर्थः। एवम् अन्यत् उदाहरणं दत्तम्, आविष्कृतम्। आविस् इति किञ्चित् अव्ययम्, आविः आविस् इति आसीत्, ततः आविः कृतम् इति भवति विसर्गः। इदानीम् अत्र इकारः उपधायाम् अस्ति, पुनः अयं विसर्गः प्रत्ययस्य अवयवः न, किन्तु आविस् इति अव्ययस्य अयम् अवयवः। अतः अस्य विसर्गस्य स्थाने षकारः भवति, तस्मात् आविष्कृतम् इति रूपं सिद्ध्यति। आविष्कारः इत्यत्रापि अनेनैव सूत्रेण षकारः, आविष्कारः, आविष्कृतम्, आविष्करोति। एवं दुष्कृतम् इति तृतीयम् उदाहरणं वर्तते। अत्र उकारः उपधायाम् अस्ति, दुस् इति अपि कश्चन उपसर्गः, तस्य सकारस्य स्थाने विसर्गः भवति। अतः अयमपि विसर्गस्य अवयवः न, किन्तु उपसर्गस्य अवयवः। तस्मात् अत्रापि विसर्गस्य षकारे कृते दुष्कृतम् इति रूपम्। विसर्गात् पूर्वम् इकारः अथवा उकारः भवेत्। इकारोकारोपधस्य इत्युक्तम्। उपधा इति पदं पूर्वमपि आगतमस्ति। उपधा नाम अन्त्यात् पूर्वः वर्णः। विसर्गः अन्तिमः चेत् तस्मात् पूर्वः वर्णः उपधा भवति। उपधायाम् इकारः अथवा उकारः भवेत्, अर्थात् उपसर्गात् पूर्वम् इकारः अथवा उकारः भवेत्। द्वितीयं विसर्गः प्रत्ययस्य अवयवः न भवेत्, तदा तस्य विसर्गस्य स्थाने षकारः भवति। अतः दुष्कृतम् इत्यत्रापि षकारः। एवमेव निष्कलङ्कः इत्यत्रापि अनेनैव निस् इति कश्चन उपसर्गः, तत्र इकारः उपधायाम् अस्ति। विसर्गे कृते निः इति विसर्गे कृते सः विसर्गः प्रत्ययस्य अवयवः न, किन्तु उपसर्गस्य अवयवः। अतः ककारे परे विसर्गस्य स्थाने षकारः भवति। वाट् अबौट् दुःखम्? दुःखम् इत्यत्र अपवादः कोऽपि नास्ति। कुप्पोः कप्पौ च इति प्रवर्तते, अतः जिह्वामूलीयः दुःखम्, जिह्वामूलीयस्य उच्चारणम्। इकारः उकारः तत्र किमर्थं न प्रवर्तते? दुःखम्। इकारोकारोपधस्य प्रत्ययस्य अवयवः व्युत्पत्तिः द्रष्टव्यं। दुःखम् इत्यस्य एकं निमिषम् अस्ति वा पश्यामि। तत्र तु दुःख इत्येव धातुः।
एवञ्च तत्र दुः इति दुस् इति उपसर्गः न दुस् इति उपसर्गः तस्मात् कश्चन ख इति प्रत्ययः न दुःखम् इत्यत्र दुःख इति धातोः रूपं तत् तस्मात् दुःखधातोः कश्चन प्रत्ययः भवति एवञ्च तत्र उपधायाम् उकारः नास्ति उपधायां विसर्गः वर्तते दुःख इति ककारान्तः धातुः भवति अतः उपधायाम् उकारः एव न लभ्यते तस्मात् तत्र इदं सूत्रं न प्रवर्तते उपसर्ग विसर्गः अन्ते भवेत् तस्मात् पूर्वम् इकारः अथवा उकारः भवेत् दुःखमिति ककारान्तः धातुः इति कारणात् तत्र विसर्गः अन्ते नास्ति विसर्गः उपधायाम् अस्ति अस्तु दुःखम् इत्यत्र इदं सूत्रं न प्रवर्तते एवञ्च जिह्वामूलीये कृते अथवा विसर्गः भवितुमर्हति दुःखं दुःखं यथा शक्यते How about निश्वासः निश्वासः इत्यत्रापि शक्यते अनेनैव तत्रापि निस् इति उपसर्गः अतः निश्वासः इत्यत्र अनेनैव शक्यम् निश्वासः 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 निः निश्वासः सम्यक् समीचीनम् उदाहरणम् अनेन सूत्रेण बहुत्र शक्त्वं भवति इदुदुपथस्य च अप्रत्ययस्य इत्यनेन किन्तु एतादृश उपसर्गः भवेत् तथा अव्ययं भवेत् निस् दुस् इति उपसर्गाः अथवा आविस् इति अव्ययं दर्शितम् एतादृश स्थाने एव अनेन शक्त्वं भवति इदानीम् अप्रत्ययस्य इत्युक्तं प्रत्ययस्य अवयवः न भवेत् इति उक्तं किम् उदाहरणम् इति चेत् अग्निः करोति अग्निः करोति इत्यत्र अन्ते विसर्गः वर्तते उपधायाम् इकारः अपि अस्ति अग्नि इकारः अस्ति उपधायाम् किन्तु अयं यः विसर्गः सः प्रत्ययस्य अवयवः कथम् अग्निशब्दात् प्रथमा विभक्तौ एकवचने स इति प्रत्ययः भवति स इति कश्चन प्रत्ययः अयं सुप्रत्ययः अग्नि स ततः परं तस्य स्थाने रेफः विसर्गः अग्निः इति रूपम् अतः अत्र विसर्गः प्रत्ययस्य अवयवः तस्मात् इकारः उपधायाम् अस्ति चेदपि प्रत्ययस्य अवयवः अयं विसर्गः इत्यतः अस्य विसर्गस्य स्थाने शकारः न भवति अतः अग्निः करोति अथवा अग्निः करोति इति रूपम् एवं उकारोपधस्य उदाहरणं वर्तते वायुः करोति अत्रापि वायु इति उकारान्तः शब्दः प्रथमा विभक्तौ एकवचने स इति प्रत्ययः भवति तस्य स्थाने रेफः ततः विसर्गः अतः अयं विसर्गः प्रत्ययस्य अवयवः तस्मात् उपधायाम् उकारः वर्तते चेदपि अयं प्रत्ययस्य अवयवः इत्यतः वायुः करोति इत्यत्र विसर्गस्य स्थाने शकारः न भवति तस्मात् जिह्वामूलीयः एव वायुः करोति पक्षे विसर्गः वायुः करोति इति रूपम् अस्तु दुःशासन इति पदम् उक्तम् तत्र तु किम् अस्ति दुःशासन तत्र शकारः खलु वर्तते ककारः अपि नास्ति पकारः अपि नास्ति कुप्पोः परयोः इदं सूत्रं ककारे पकारे च परे तत्र दुःशासन शकारः अस्ति ककारः अपि नास्ति पकारः अपि नास्ति एवञ्च कुप्पोः कः भवति इत्यस्य प्राप्तिरपि नास्ति प्राप्तिः नास्ति चेत् अपवादस्यापि सम्भवः नास्ति अतः दुःशासन इति स्तोः स्तुना योगे स्तुः
स्तुत्वसन्धेः उदाहरणं दुस् शासन सकारस्य स्थाने स्तोस्तु नास्तु इत्यनेन शकारः भवति दुःशासन इति रूपं सिद्ध्यति। अतः विसर्गसन्धेः कोऽपि सम्बन्धः नास्ति अत्र स्तुत्वसन्धिः भवति। निश्वासः इति पृष्टं खलु भवता। एवमेवं निश्वासः इति तत्रापि न भवति। किमर्थं शकारः अस्ति अत्रापि समानः क्लेशः। निश्वास शकारः अस्ति, शकारः अस्ति स्तुत्वसन्धिरेव भवितुमर्हति। निष्कलङ्कः इति उदाहरणं सम्यक्, ककारः अस्ति अतः सम्यक् समीचीनम् उदाहरणं। निश्वासः इति उदाहरणमपि समीचीनं न, किमर्थं शकारः अस्ति, केवलं निस् इति उपसर्गः अस्ति इति कारणेन उदाहरणं न भवति। अग्रे ककारः अथवा पकारः भवेत्। निश्वासः इत्यपि अस्य सूत्रस्य उदाहरणं न भवति, स्तोस्तु नास्तु इत्यस्य उदाहरणं भवितुमर्हति। अस्तु, अतः निश्वासः दुःशासनः इत्यादिकम् अस्य उदाहरणं न, ककारः एव नास्ति अत्र। निष्कलङ्कः इति उदाहरणं भवति। एवम् आविष्कृतं निष्प्रत्यूहं दुष्कृतम् आविष्कारः एतादृशानि यत् ककारः अथवा पकारः वर्तते तादृशमेव अस्य सूत्रस्य उदाहरणं भवितुमर्हति। अस्तु, निष्क्रीणाति एवं निष्क्रीणाति निष्क्रीणाति सत्यं तत्र भवितुमर्हति। निष्क्रयण निष्क्रयणं निष्क्रमणम् इत्यपि अस्ति। निष्क्रमणं निष्क्रयणं तत्र भवितुमर्हति अनेन सूत्रेण। तत् समीचीनम् उदाहरणं, ककारः अपि वर्तते अतः निष्क्रमणम् इति संस्कारेषु अपि उच्यते निष्क्रमणम् इति। तादृशानि उदाहरणानि भवेत्, ककारः अथवा पकारः भवेत्। पूर्वम् आधिक्येन उपसर्गः एव भवन्ति, निस् दुस् इत्यादयः। अस्तु, एवञ्च अग्रिमम् एकं वाक्यमस्ति अत्र। एकादेशशास्त्रनिमित्तकस्य न षत्वम्। एकादेशशास्त्रनिमित्तकस्य कस्य विसर्गस्य एकादेशशास्त्रं निमित्तं यस्य सः एकादेशशास्त्रनिमित्तकः। बहुव्रीहि समासः वर्तते। निमित्तक ककारः अस्ति, ककारः अस्ति प्रायः बहुव्रीहि समासः भवति। एकादेशशास्त्रं निमित्तं यस्य सः एकादेशशास्त्रनिमित्तकः। कः सः? विसर्गः। तादृशस्य विसर्गस्य षत्वं न भवति। इस उदाहरणं प्रदर्शयामि, तदा स्पष्टं भवति। मातुः कृपा इति उदाहरणम् अत्र दत्तं। प्रथमं मातुः इति रूपं कथं सिद्ध्यति इति अवलोकनीयं भवति। मातृशब्दस्य षष्ठी विभक्तिः एकवचनं मातुः इति। तत्र अस् इति प्रत्ययः षष्ठ्याम् एकवचने, मातृ इति प्रातिपदिकं। प्रातिपदिकं नाम यस्मात् सुप्रत्ययः क्रियन्ते तत् प्रातिपदिकम् इति व्यवह्रियते। सुप्रत्ययः क्रियन्ते चेत् सुबन्तरूपाणि सिद्ध्यन्ति। रामः रामौ रामाः इत्यादीनि। एवं माता मातरौ मातरः एतादृशरूपाणि सिद्ध्यन्ति। मातृ इति प्रातिपदिकं, ऋकारान्तात् प्रातिपदिकात् षष्ठ्याम् एकवचने अस् इति प्रत्ययः भवति। मातृ अस् इति स्थिते तत्र किञ्चित् सूत्रमस्ति। ऋत उत् इति। सद्यः
सूत्रस्य विषये चिन्ता मास्तु, किं कार्यं भवति इति वदामि। अग्रे यदा वयम् अजन्तपुल्लिङ्गप्रकरणं पठामः तदा पुनः मातृशब्दस्य प्रक्रियां जानीमः एव। इदानीं मातृ अस् इति स्थिते ऋत उत् इति सूत्रेण ऋकारस्य अकारस्य च स्थाने, द्वयोः स्थाने उर् इति कश्चन आदेशः भवति। ऋकारस्य अकारस्य, अतः अयम् एकादेशः, द्वयोः वर्णयोः स्थाने एकः आदेशः भवति, एकादेशः अयम्। अतः किं सिद्ध्यति इदानीं ऋकारस् अकारयोः स्थाने उर् इति आदेशे कृते मातुर्स् इति जातम्। मातृ अस् इति आसीत्, ऋकारः अकारः द्वयोः स्थाने उर् इति आदेशः, इदानीं मातुर्स् इति जातम्। ततः सकारस्य लोपः भवति, मातुर् इति अवशिष्यते। अस्य रेफस्य स्थाने विसर्गः, मातुः इति रूपम्। अस्तु, मातृ अस् ऋकारः अकारः उभयोः स्थाने, द्वयोः वर्णयोः स्थाने एकादेशः। कः एकः आदेशः? उर् इति एकः आदेशः। एवम् एकादेशे कृते मातुर्सु इति रूपं सिद्धं। सकारस्य लोपः, रात् सस्य इति सूत्रमस्ति, लोपे कृते मातुर् इति रूपं सिद्ध्यति, रेफस्य विसर्गे मातुः। इदानीं मातुः कृपा इति स्थिते षकारः भवति उत न इति प्रश्नः। किमर्थं? तत्र विसर्गः वर्तते, मातुः इत्यत्र विसर्गात् पूर्वम् उकारः अस्ति, एवञ्च उकारोपथः जातः। अयं विसर्गः प्रत्ययस्य न, एकादेशस्य अयं विसर्गः। उर् इति एकादेशः, तत्र यः रेफः आसीत् तस्य स्थाने विसर्गः कृतः। प्रत्ययः स इति, तस्य तु लोपः जातः अस्ति। एवञ्च अत्र शक्यते अत्रापि विसर्गस्य षकारः भवति उत न इति प्रश्ने तदर्थम् इदं वाक्यम् आरब्धं। किमुच्यते? एतादृशस्थाने विसर्गस्य षकारः न भवति। एकादेशशास्त्रनिमित्तकस्य अयं यः विसर्गः वर्तते सः एकादेशशास्त्रं निमित्तीकृत्य आगतः। एकादेशः उर् इति, एकादेशशास्त्रम् उरत् ऋतौत्, ऋतौत् इति सूत्रेण अयम् उर् इति आदेशः भवति। शास्त्रं नाम सूत्रम्, एकादेशविधायकं सूत्रं ऋतौत् इति। एकादेशशास्त्रं निमित्तीकृत्य अयं विसर्गः आगतः। एतादृशस्थाने विसर्गस्य षकारः न भवति, अर्थात् यत्र एकादेशः भवति तत्र विसर्गस्य षकारः न भवति। तस्मात् मातुः कृपा इत्यत्र विसर्गस्य षकारः न भवति। अतः मातुः कृपा अथवा मातुः कृपा इत्येव रूपम्। मातुष् इति षकारः न सम्भवति। एकादेशशास्त्रेण सिद्धः अयं रेफः। एकादेशशास्त्रं ऋतौत् इति, तेन सूत्रेण अत्र रेफः उर् इति आदेशः कृतः, तत्सम्बद्धः अयं विसर्गः। एवञ्च अयं विसर्गः एकादेशशास्त्रनिमित्तकः, एकादेशशास्त्रं निमित्तं यस्य ऋत उत् इति सूत्रम् अस्य विसर्गस्य निमित्तं कारणम्। अतः अयं विसर्गः एकादेशशास्त्रनिमित्तकः। एतादृशस्य विसर्गस्य न षत्वं न भवति इति अस्य वाक्यस्य अर्थः। अस्तु, कथं ज्ञातमिदं?
सूत्रेण उक्तं खलु कथं ज्ञातम् इति प्रश्ने उत्तरं वदन्ति कस्कादिषु भ्रातुष्पुत्रशब्दस्य पाठात्। कस्कादिषु च इति सूत्रम् अस्माभिः पूर्वस्मिन् प्रकरणे दृष्टम्। तत्र किं विधीयते? विसर्गस्य स्थाने सकारः एव विधीयते। अकारात् विसर्गः चेत् सकारः, इणः अग्रे विसर्गः अस्ति चेत् षकारः भवति इति कस्कादिगणे अस्माभिः दृष्टमस्ति। कः कः, कस्कः, कान् कान्, कांस्कान् इत्यादीनि उदाहरणानि तत्र आसन्। तस्मिन्नेव गणे भ्रातुष्पुत्रः इति शब्दः अपि पठितः। भ्रातुः पुत्रः, भ्रातुष्पुत्रः। भ्रातुः पुत्रः इति उपध्मानीयः न भवति, भ्रातुष्पुत्रः इति प्रयोगः। एवञ्च भ्रातुष्पुत्रः तस्मिन् गणे पठितः। किमर्थं तस्मिन् गणे पठितः इति प्रश्नः भवति। यदि अनेन इदुदुपथस्य च प्रत्ययस्य इति सूत्रेण एव भ्रातुष्पुत्रशब्दे षकारः भवितुमर्हति, तर्हि कस्कादिगणे भ्रातुष्पुत्रशब्दस्य पाठः व्यर्थः। किन्तु तस्मिन् गणे सः शब्दः पठितः अस्ति। तेन किं ज्ञायते इति चेत् एकादेशशास्त्रं निमित्तीकृत्य यत्र विसर्गः वर्तते तत्र षत्वं न भवति। एवञ्च भ्रातुष्पुत्रः इत्यत्रापि इदुदुपथस्य इत्यनेन षत्वं न प्राप्तं, किन्तु षत्वं भवेदिति कारणात् कस्कादिगणे पाठः कृतः पुनः। अनेन सूत्रेण न प्राप्यते इति कारणात् तत्र पाठः कृतः। यदि अनेन सूत्रेणैव षत्वं भवति तस्मिन् गणे पाठः व्यर्थः। तस्मिन् गणे भ्रातुष्पुत्रशब्दः पठितः इत्यतः इदुदुपथस्य च इति सूत्रेण एतादृशस्थाने षत्वं न भवति इति ज्ञायते। अतः कस्कादिषु भ्रातुष्पुत्रशब्दस्य पाठात् किं ज्ञायते? एकादेशशास्त्रं निमित्तीकृत्य यत्र विसर्गः भवति तत्र षत्वं नास्ति इति ज्ञायते। तेन इह न, इह अस्मिन् मातुः कृपा इत्यत्र षत्वं न भवति। अयं शब्दः कस्कादिगणे नास्ति, तस्मात् इदुदुपथस्य इति सूत्रेण तु अत्र षत्वं न भवति। अतः मातुः कृपा इत्येव रूपम्, अथवा मातुः कृपा इति विसर्गः अपि शक्यते। अस्तु, अलूक्षा इति उदाहरणं दत्तं। का व्युत्पत्तिः इति अवलोकनीयं भवति। लूक्ष अयं वैदिकः शब्दः रूक्षशब्दः। प्रकारस्य लकारः भवति वेदे। न रूक्षः अरूक्षः, रेफस्य लकारे अलूक्षः। अस्य सूत्रस्य कोऽपि सम्बन्धः नास्ति इति भाति। अस्तु, इदं ज्ञातम् इति चिन्तयामि। एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति। कथं ज्ञातं? कस्कादिगणे भ्रातुष्पुत्रशब्दस्य पाठात्। तेन मातुः कृपा इत्येव रूपं, मातुष्कृपा इति न भवति, किन्तु भ्रातुष्पुत्रमिति भवति कस्कादिगणे पठितत्वात्। अतः भ्रातुः पुत्रः इति न भवति। यदि विभज्य उच्यते भवेत् भ्रातुः पुत्रः इति पृथक्तया उच्यते चेत् भवेत्, किन्तु यदि संहिता क्रियते तर्हि भ्रातुष्पुत्रः इति वक्तव्यम्। अस्तु, अग्रिमं वार्तिकमस्ति। तस्मिन्नेव सूत्रे मुहुसः प्रतिषेधः। मुहुस् इति किञ्चित् अव्ययम्। अस्य अव्ययस्य यः सकारः तस्यापि विसर्गः भवितुमर्हति। मुहुः इति, मुहुर्मुहुः इति रूपं श्रुतं स्यात्। तस्य विसर्गस्य षकारः न भवति।
मुहुसः प्रतिषेधः प्रतिषेधः वक्तव्यः मुहुस्थिति इत्यत्र प्रत्ययस्य विसर्गः न अयम् अव्ययस्य विसर्गः एवञ्च अस्य विसर्गस्य षकारः प्राप्तः तस्मात् इदं वार्तिकम् आरब्धं निषेधार्थम् एवञ्च मुहुः कामा इत्यत्र मुहुष्कामा इति रूपं न भवति तस्य प्रतिषेधः कृतः अतः मुहुः कामा अथवा मुहुः कामा इत्येव रूपम् एवं मुहुः करोति इत्येव मुहुष्करोति इति न भवति अस्तु अग्रिमं सूत्रं तिरसः अन्यतरस्यां तिरस् इति अव्ययं तत्रापि पूर्वेण सूत्रेण ईदुदुपथस्य च प्रत्ययस्य इति सूत्रेण नित्यं षकारः प्राप्तः अनेन विकल्प्यते विकल्पेन षकारः भवति इति उच्यते अन्यतरस्याम् इत्यस्ति अन्यतरस्याम् इत्युक्ते विकल्पेन तिरसः विसर्गस्य सः वा स्यात् कुप्पोः परयोः किम् उदाहरणं तिरस्कर्ता अथवा तिरः कर्ता रूपद्वयमपि साधु एवं तिरस्कारः तिरःकारः रूपद्वयमपि साधु विकल्पेन सकारः भवति तिरस्कारः तिरस्करोति तिरस्कर्ता तिरस्क्रिया सर्वत्र विकल्पः तिरःकरोति तिरस्करोति तिरःकारः तिरस्कारः तिरःकर्ता तिरस्कर्ता सर्वत्र रूपद्वयं सम्भवति रूपत्रयमपि भवति किमर्थं यदि विकल्पेन सकारश्चेत् पक्षे जिह्वामूलीयः सोऽपि पक्षे एव भवति इति कारणात् विसर्गः अपि अस्ति किन्तु रूपत्रयं वक्तुं शक्यते तिरस्कर्ता इति सकारपक्षे तिरःकर्ता अथवा तिरःकर्ता पक्षे जिह्वामूलीयः पक्षे विसर्गः त्रीणि रूपाणि भवितुमर्हन्ति अत्र अस्तु तिरसः अन्यतरस्याम् इत्युक्तम् अग्रिमं सूत्रं द्विस्त्रिश्चतुरिति कृत्वोऽर्थे द्विः त्रिः चतुः इति कृत्वोऽर्थे इति सूत्रं कृत्वोऽर्थे वर्तमानानाम् इत्यस्ति कृत्वोऽर्थो नाम कः चेत् कृत्वसुच् इति कश्चन प्रत्ययः वर्तते अयं कश्चन तद्धितप्रत्ययः उदाहरणं वक्तव्यं चेत् पञ्चकृत्वः इत्यस्य पञ्चवारम् इत्यर्थः आवृत्तिः पञ्चवारम् इति वक्तव्ये पञ्चकृत्वः इति प्रयोगः एवं दशकृत्वः नमस्करोति दशवारं नमस्करोति इति वक्तव्ये दशकृत्वः नमस्करोति इति प्रयोगः सम्भवति एवञ्च तत्र संख्यायाः आवृत्तिः इत्यर्थे कृत्वसुच् इति कश्चन तद्धितप्रत्ययः अस्ति तस्मिन्नेव अर्थे अन्येपि प्रत्ययः विहितः अतः अत्र कृत्वोऽर्थे इत्युक्तं कृत्वसुच् प्रत्यये इति न उक्तं तस्मिन् अर्थे ये प्रत्ययाः सन्ति तेपि प्रत्ययाः अत्र स्वीक्रियन्ते अतः कृत्वोऽर्थे द्विः इति पदं कृत्वोऽर्थेपि भवितुमर्हति द्विः इत्यस्य द्विवारम् इत्यपि अर्थः अस्ति किन्तु कृत्वोऽर्थे द्विवारम् इति अर्थे द्विः इति प्रयोगः वर्तते एवं त्रिः इति प्रयोगः द्विवारम् इत्यर्थे अस्ति चतुः इति प्रयोगः चतुर्वारम् इत्यर्थे अस्ति द्विः करोति द्विवारं करोति इत्यर्थे द्विः करोति अथवा द्विः नमस्करोति इति प्रयोगः अयं कृत्वोऽर्थे प्रयोगः अस्तु एवञ्च द्विः त्रिः चतुः एते शब्दाः यदा कृत्वोऽर्थे भवन्ति कृत्वसुच् प्रत्ययस्य यः अर्थः तस्मिन् अर्थे यदा द्विः त्रिः चतुः एते शब्दाः भवन्ति तदा
एतेषां विसर्गस्य षकारः विकल्पेन भवति कुप्पोः परयोः। अन्यत् सर्वं समानं विकल्पेन भवति इति पूर्वमपि उक्तम्, अत्र अनुवर्तते कुप्पोः परयोः। किन्तु केषां विसर्गस्य द्विः त्रिः चतुः एतेषामेव विसर्गस्य एते कीदृशाः भवेयुः? कृत्वोऽर्थे भवेयुः। कृत्वोऽर्थे विद्यमानानाम् एतेषां विसर्गस्य षकारः भवति कुप्पोः परयोः। उदाहरणं दत्तं द्विष्करोति, द्विः करोति, कः अर्थः? द्विवारं करोति इत्यर्थः। एतस्मिन् अर्थे द्विः करोति इति प्रयोगे कृते विसर्गस्य षकारे द्विष्करोति अथवा द्विः करोति। अयम् अध्ययनं द्विष्करोति, द्विवारम् अध्ययनं करोति इति वक्तुम् अयम् अध्ययनं द्विष्करोति इति वक्तुं शक्यते। एवं त्रिः करोति, त्रिष्करोति अथवा त्रिः करोति, त्रिः करोति रूपत्रयं सम्भवति विकल्पेन षकारः इति उक्तत्वात्। षकारः अपि सम्भवति, द्विष्करोति, त्रिष्करोति, चतुष्करोति इत्येवम्, अथवा चतुः करोति। अस्तु, अतः एव इत्यादि इति लिखितम्, अन्यत् अस्माभिः चित्तूह्यम् इति। कृत्वोऽर्थे किम् इति प्रश्नः। कृत्वसुच् प्रत्ययस्य यः अर्थः तस्मिन् अर्थे इति उक्तम्। एवञ्च यदि सः अर्थः नास्ति तर्हि किम्? तर्हि अनेन सूत्रेण विकल्पेन शब्दं न भवति। उदाहरणं चतुष्कपालः इति दत्तमत्र। चतुष्कपालः इति पदं वेदे तत्र वैदिकप्रक्रियायां प्रयुज्यते। श्रौतप्रयोगेषु इदं पदमस्ति। तत्र कः अर्थः इति चेत् कपालः नाम कश्चन पात्रविशेषः तत्र श्रौतयज्ञप्रक्रियायां प्रयुज्यते। चतुर्षु कपालेषु संस्कृतः पुरोडाशः। पुरोडाशः इति आहुत्यर्थं दीयमानं किञ्चित् द्रव्यं यज्ञकाले, सः पुरोडाशः इति व्यवह्रियते। चतुर्षु कपालेषु नाम चतुर्षु पात्रेषु संस्कृतः पुरोडाशः, सः चतुष्कपालः इति कथ्यते। चतुर्षु कपालेषु संस्कृतः पुरोडाशः इत्यर्थः। अत्र चतुर्षु कपालेषु इत्यर्थः, चतुर्वारं कपालेषु इत्यर्थः न, अर्थात् कृत्वोऽर्थः नास्ति। चतुर्षु पात्रेषु, चत्वारि पात्राणि, एकं द्वे एवं चत्वारि पात्राणि, न तु चतुर्वारं पात्रेषु इति अर्थः। अतः अत्र चतुर्शब्दः अस्ति चेदपि अयं कृत्वोऽर्थे नास्ति। तस्मात् अत्र अनेन सूत्रेण द्विस्त्रिश्चतुर् इति सूत्रेण विकल्पेन शब्दं न भवति। तर्हि किं भवति? इदुदुपधस्य च इति सूत्रेण नित्यमेव षत्वम्। अतः चतुष्कपालः इति एकमेव रूपं सिद्ध्यति, त्रीणि रूपाणि न भवन्ति। चतुःकपाल इत्यादि रूपाणि न सिद्ध्यन्ति। अतः षत्वं न भवति इति न, षत्वं विकल्पेन न भवति, पूर्वेण सूत्रेण नित्यमेव भवति अत्र षत्वम् इति विशेषः। अस्तु, एवञ्च कृत्वोऽर्थे विद्यमानानां द्विः त्रिः इत्यादीनामेव विकल्पेन षत्वं। कृत्वोऽर्थे नास्ति चेत् तदा विकल्पेन शब्दं न भवति, पूर्वेण नित्यं भवितुमर्हति। अस्तु, प्रश्नः अस्ति वा अत्र? अग्रिमं सूत्रम् इसुसोः सामर्थ्ये। इस् उस् इति प्रत्ययः, इस् इति कश्चन प्रत्ययः, उस् इति कश्चन प्रत्ययः। इसुसोः विसर्गस्य, इस् प्रत्ययस्य सकारस्य विसर्गः भवति चेत्, एवं उस् प्रत्ययस्य सकारस्य विसर्गः भवति चेत् तस्य विसर्गस्य षकारः भवति विकल्पेन कुप्पोः। तत्र ईदुदुपधस्य च अप्रत्ययस्य इति उक्तम् आसीत्। प्रत्ययस्य अवयवः चेत् षत्वं नास्ति इति उक्तं, किन्तु अनेन सूत्रेण विकल्पेन षत्वं विधीयते। इस् प्रत्ययस्य उस् प्रत्ययस्य सकारः चेत्,
इस् प्रत्ययस्य उस् प्रत्ययस्य च विसर्गः चेत्। अस्तु, अतः तस्य बाधकं सूत्रमिदम्। इसुसोः विसर्गस्य शः स्यात् कुप्पोः परयोः। किम् उदाहरणं? सर्पिष् करोति। सर्पिष् इत्यत्र सर्पिस् इति शब्दः अयम् इस् प्रत्ययान्तः, अतः अस्य विसर्गस्य स्थाने विकल्पेन शकारः, शकारे कृते सर्पिष् करोति इति रूपम्। सर्पिष् करोति इत्यस्य कः अर्थः? घृतं करोति, प्रायः घृतं निर्माति इत्यर्थे। घृतं करोति इति वक्तुं सर्पिष् करोति। विकल्पेन इत्यतः सर्पिः करोति अथवा सर्पिः करोति। एवम् उस् प्रत्ययान्तस्य उदाहरणं धनुष् करोति। धनुस् इति सकारान्तः उस् प्रत्ययान्तः शब्दः, अस्य विसर्गः, विसर्गस्य षत्वं भवति धनुष् करोति। विकल्पेन इत्यतः धनुः करोति अथवा धनुः करोति इति रूपम्। धनुष्पाणिः इति उदाहरणं दत्तम्। एवं धनुष्पाणिः सत्यम्, अत्रापि अनेन सूत्रेण एव षत्वं समीचीनम् उदाहरणं धनुष्पाणिः इति। अस्तु, अतः इसुसोः विसर्गस्य शकारः विकल्पेन भवति कुप्पोः परयोः। अत्र सामर्थ्ये इति पदमस्ति, तद्विषये किञ्चित् वक्तव्यं भवति, अग्रिमपाठे वदिष्यामि। धनुष् करोति धनुः करोति इति। सामर्थ्यम् इह विपेक्षा इत्युक्तम्, इदं प्रायः अग्रिमपाठे चर्चयामः। किञ्चिदेव अवशिष्टमस्ति, एकस्मिन् पाठे विसर्गसन्धिप्रकरणं समाप्यते, ततः अग्रिमं स्वादिसन्धिप्रकरणम्। सूत्रद्वयम् अवशिष्टम् इतोपि। अस्तु, प्रश्नाः सन्ति वा? किम् अस्माभिः पठितम् इति चेत् कुप्पोः कः पौच इत्यस्य अपवादसूत्राण्येव दृष्टानि। कुप्पोः कः पौच इत्यनेन ककारे खकारे, पकारे फकारे च परे जिह्वामूलीयः उपध्मानीयः च विधीयते, तस्य अपवादाः बहवः सन्ति। ते सर्वेपि अस्मिन् प्रकरणे सङ्गृहीताः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।